ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र कारकप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे सप्तविंशः पाठः गतपाठः प्रवृत्तः। अस्मिन् सप्तविंशे पाठे तत्र आदौ तावत् अस्माभिः सूत्रं पठितम् आख्यातोपयोगे इति। तत्र नियमपूर्वकविद्यास्वीकारे वक्ता प्राक्संज्ञः स्यात् इति अर्थः दृष्टः। ततः उपाध्यायात् अधीते इति तत्र उदाहरणं दृष्टं। ततः तत्र प्रत्युदाहरणं दृष्टं यत् उपयोगे किं तत्र नियमपूर्वकविद्या स्वीकारः नाम उपयोगः इति भवति। प्रायः अस्य प्रत्युदाहरणस्य चर्चा गतपाठे त्यक्ता अभूत् इति चिन्तयामि। अस्तु, अधुना कुर्मः। नटस्य गाथां शृणोति इति नाम अत्र सामान्यतया श्रवणं वर्तते। कश्चन नटः वर्तते, सः श्रावयति, एषः शृणोति, तावदेव। नाम अत्र नियमपूर्वकविद्यास्वीकारप्रसङ्गः नास्ति। अतः प्रकृते नटस्य इति षष्ठी एव भवति। तदनन्तरं जनिकर्तुः प्रकृतिः इति सूत्रं पठितं। जायमानस्य हेतुः अपादानं स्यात् इति सूत्रस्य अर्थः दृष्टः। ब्रह्मणः प्रजाः प्रजायन्ते इति अत्र उदाहरणम् अस्माभिः दृष्टं। तत्र उपादानकारणमेव हेतुः अत्र स्वीक्रियते, निमित्तकारणं तु न स्वीक्रियते इति तत्र सिद्धान्तः कश्चन व्याख्यायाम् अस्माभिः पठितः। ततः भुवः प्रभवः इति सूत्रं पठितं। तत्र भूधातोः तत्र प्रयोगे प्रभवः यः भवति तस्य अपादानसंज्ञा भवति इति अस्माभिः तत्र दृष्टं। नाम भूधातोः कर्तुः उत्पत्तिस्थानं यद् भवति तस्य अपादानसंज्ञा भवति इति अर्थः तत्र सूत्रस्य दृष्टः। तत्र भूकर्तुः प्रभवः तथा इति सूत्रार्थः उक्तः। तथा नाम अपादानसंज्ञकः इति भावः। हिमवतो गङ्गा प्रभवति इति उदाहरणं तत्र दृष्टं। हिमवतः इति पञ्चमी दृष्टा। ततः तत्र प्रकाशते इत्यर्थः इति अर्थः तत्र दृष्टः। तदनन्तरं ल्यब्लोपे कर्मण्यधिकरणे च इति वार्तिकमेकं पठितम् अस्माभिः। तत्र ल्यबन्तस्य अप्रयोगे सति तत्र लोपः इत्यनेन अप्रयोगः इति विवक्षितः। गम्यमान तदर्थं प्रति कर्मणि अधिकरणे च पञ्चमी विभक्तिः भवति इति तत्र अस्माभिः वार्तिकस्य अस्य अर्थः दृष्टः। ततः प्रासादात् प्रेक्षते, आसनात् प्रेक्षते इति उदाहरणद्वयं दृष्टं। तस्य क्रमशः अर्थः प्रासादमारुह्य प्रेक्षते, आसनमारुह्य आसने उपविश्य प्रेक्षते इति अर्थः दृष्टः। एवमेव उदाहरणान्तरं दृष्टं श्वशुरात् जिह्रेति। तत्र श्वशुरं वीक्ष्य जिह्रेति इति अर्थः दृष्टः। अत्र सर्वत्रापि ल्यबन्तस्य अप्रयोगे सति नाम तत्र क्वचित् कर्मणि पञ्चमी विभक्तिः, क्वचित् च अधिकरणे पञ्चमी विभक्तिः अस्माभिः दृष्टा। ततः गम्यमानापि क्रिया कारकविभक्तीनां निमित्तं भवति इति कृत्वैव अत्र ल्यबन्तं यद् अत्र गम्यमानं भवति नाम ल्यबन्तगम्यमाना क्रिया या भवति तस्याः क्रियायाः क्वचित् कर्म भवति, क्वचित् अधिकरणं भवति। तस्मिन् अधिकरणे तत्र
पञ्चम्याः विधानं क्रियते। ततः तत्र उक्तमपि कस्मात् त्वं नद्याः, नाम अत्र कस्मात् आगतोऽसि, नद्याः आगतोऽस्मि, नाम आगतोऽसि आगतोऽस्मि इति एवं क्रियाणाम् अध्याहारः कृतः भवति। तदनन्तरं यतश्चाध्वकालनिमानं ततः पञ्चमी इति वार्तिकं पठितं। तदनन्तरं तद्युक्तादध्वनः प्रथमा सप्तम्यौ इति वार्तिकं पठितं। ततः कालात् सप्तमी च वक्तव्या इति वार्तिकं पठितं। नाम अवधिवाचकात् तु पञ्चमी विभक्तिः भवति। पुनः कालवाचकः यः शब्दः तस्मात् अनैव अध्ववाचकः यः शब्दः तस्मात् प्रथमा अपि भवति, सप्तमी अपि भवति। अपि च तत्र कालवाचकः यदि शब्दः वर्तते तस्मात् तु सप्तमी विभक्तिः एव भवति। अतः वनात् ग्रामो योजनं योजने वा इत्येकम् उदाहरणं, कार्तिक्याः आग्रहायणी मासे इति च उदाहरणान्तरं तत्र अस्माभिः दृष्टं। तदनन्तरम् अस्माभिः सूत्रारम्भः कृतः। अन्यारादितरर्थे दिक्शब्दानां सूत्रपदाया हि युक्ते इति। अस्य सूत्रस्य विग्रहः अस्माभिः कृतः। सूत्रे परिगणिताः ये सन्ति शब्दाः तेषां शब्दानां योगे अथवा तैः शब्दैः योगे पञ्चमी विभक्तिः भवति इति अर्थः अपि दृष्टः। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। कार्तिक्या इति कार्तिक्याः मासे आग्रहायणी इत्यन्वयः। अत्र मासात्मकं कालपरिमाणं कार्तिक्याः पूर्वावधिना परिच्छिद्यते। कस्मादारभ्य मासे इत्याकाङ्क्षोत्थानात् मास इति सप्तम्यास्तु स्वोत्तराव्यवहितकालवृत्तित्वमर्थः कार्तिकपौर्णमास्यात्मकपूर्वावधिकमासोत्तरकाले मार्गशीर्षपौर्णमासीत्यर्थः। तदनन्तरं तत्र व्याख्यायाम् अन्यारात् युक्त इति भावे युक्त इत्याह एभिर्योगे इति अन्य आरात् इतर ऋते दिक्शब्द अञ्जूत्तरपद आच् आहि एतैः अष्टभिः योगे सतीत्यर्थः। तदनन्तरं ततः अग्रे उक्तं भिन्नादिशब्दयोगे अग्रे पठनीयमस्ति। एतावान् विशेषः अस्माभिः गते पाठे पठितः। तत्र अयम् अस्माकं क्रमे 27तमः पाठः अस्य प्रकरणस्य सम्पन्नः अभूत्। गतपाठः। अधुना तावत् कारकप्रकरणस्य 28तमः पाठः अस्माकं क्रमे अग्रे आरब्धो भवति। सम्यक्। तत्र 28तमे अस्मिन् पाठे तदेव अन्यारादितरर्थे दिक्शब्दानां सूत्रपदाया हि युक्ते इति सूत्रम् अवलम्ब्यैव अग्रे अस्माभिः पठनीयं वर्तते। तत्र कथयति व्याख्याता भिन्नादिशब्दयोगे पञ्चमीं साधयितुमाह अन्येत्यर्थग्रहणम् इति। नाम अन्य इति मूले द्रष्टव्यम्। अन्य इति अर्थग्रहणं नाम अन्यशब्दः तु गृह्यते एव, परन्तु अन्यशब्दस्य यः अर्थः तस्मिन् अर्थे अन्येपि शब्दाः ये प्रयुक्ताः वर्तन्ते, भिन्नादयः कतिचन शब्दाः, तैः योगे सत्यपि पञ्चमी विभक्तिः भवतु इत्येतदर्थम् अन्य इति शब्दात् केवलः अन्यशब्दे एव न गृह्यते, परन्तु अन्यशब्दसमानार्थकाः अन्ये शब्दाः अपि गृह्यन्ते इति भावः। एवं खलु। ततः कथयति
व्याख्यानादिति भावः। नाम कथं तथा उच्यते? स्वं रूपं शब्दस्य शब्दसंज्ञा इति अस्ति खलु, तथापि अत्र अर्थग्रहणं क्रियते इति चेत् व्याख्यानात्। व्याख्यानं च तत्र नाम लक्ष्यानुरोधेन भवति, लक्ष्यं पुरस्कृत्य भवति इति। यतोहि अन्यार्थे भिन्नादयः सन्ति ये शब्दाः, तैः योगे सत्यपि पञ्चमी विभक्तिः दृश्यते, श्रूयते। सा च साधनीया। साधनीया चेत् काचित् युक्तिः अन्वेष्टव्या। युक्तिः अन्वेष्टव्या चेत् प्रकृते अर्थ इति शब्दद्वारा, क्षन्तव्य, अन्य इति शब्दस्य न केवलस्य ग्रहणं, परन्तु तदर्थे विद्यमानाः अन्येऽपि शब्दाः ये सन्ति तेऽपि अत्र ग्राह्याः इति भावः अग्रे कथयति। अन्यार्थकशब्दयोगे पञ्चमी इति फलितं तदेव। अन्यशब्दः यस्मिन् अर्थे वर्तते तत्र पञ्चमी विभक्तिः भवति इति फलितं, नाम इति अर्थः अत्र ज्ञातो भवति इति भावः। अग्रे कथयति, तर्हि इतरग्रहणं व्यर्थम् अन्यार्थकत्वादेव सिद्धेः इत्यतः। नाम तर्हि अन्यशब्दस्य यः अर्थः स एव शब्दः इतरशब्दस्यापि अस्ति खलु। तर्हि कुतः इतरग्रहणं क्रियते? इतरग्रहणस्य अपेक्षा का? यदि अन्यार्थापन्नानां शब्दानां ग्रहणं प्रकृते कर्तुं शक्यते इति अस्ति, तर्हि अन्यार्थस्तु इतरशब्दस्यापि वर्तते। तर्हि इतरशब्दस्य ग्रहणं कुतः सूत्रे? तद्व्यर्थं खलु। इतरग्रहणं व्यर्थम् अन्यार्थकत्वादेव सिद्धेः इत्यतः आह किम् इतरग्रहणं प्रपञ्चार्थम् इत्युक्तम्। मूले उक्तम् इतरग्रहणं प्रपञ्चार्थं। तर्हि प्रपञ्चनं नाम किं? तद्विषये तद् कथयति अग्रे। पचिविस्तारे अन्यशब्दः, नाम प्रपञ्च इति शब्दे पचिविस्तारे नाम विस्तारार्थकः पचि इति इदित् धातुः वर्तते। एकस्तु पचपाके भवति खलु, सहन डुपचष्पाके इति भवति खलु। सहन पचिविस्तारे इदित्वान् नुं भवति, प्र उपसर्गः, प्रपञ्च अच् प्रत्ययः क्रियते अथवा प्रत्ययान्तरं क्रियते, प्रपञ्च इति शब्दः सिद्धः भवति। विस्तारार्थम्, अर्थविस्तारकथनाय इति कथयति। अन्यशब्दस्य अन्यार्थकशब्दग्रहणोपलक्षणार्थत्वकथनस्य प्रयोजनकथनार्थमिति यावत् अन्यशब्दः यः वर्तते तस्य अन्यार्थकशब्दग्रहणोपलक्षणार्थत्वकथनस्य, नाम अन्यशब्दः अन्येषामपि, नाम अन्यशब्दार्थाः सन्ति ये शब्दाः, तेषामपि ग्रहणं भवतु, तेषामपि, नाम तस्यापि उपलक्षणभूतः भवति, उपलक्षणीभूतः भवति अयं शब्दः इति प्रयोजनकथनार्थं, नाम इति प्रयोजनकथनाय तत्र इतरशब्दः अपि प्रयुक्तः वर्तते इति भावः। तन्नाम तत्र इतरशब्दस्यास्य प्रयोगः स्पष्टतार्थं वर्तते, स्पष्टप्रतिपत्त्यर्थं वर्तते इति वक्तुं शक्यते। इतरग्रहणम् अत्र पुनरपि कृतम्, अन्य इत्यनेनैव सिद्धे, तथापि इतरशब्दः अत्र गृहीतः चेत् प्रपञ्चार्थं, नाम स्पष्टतया प्रतिपत्त्यर्थम् इत्युक्तं। यद्यपि न क्रियते चेदपि चलति इति भावः। कथयति अन्यो भिन्न इतरो वेति, मूले द्रष्टव्यम्। उदाह्रियते किल, अन्यो भिन्नः इतरो वा कृष्णात् इति। कृष्णात् अन्यः अथवा भिन्नः अथवा इतरः इति एते अर्थाः तत्र भवन्ति। एवं खलु। ततः इति युगपदेव उदाहरणत्रयम् उक्तं। व्याख्याता कथयति भेदवान्, नाम उदाहरणस्य अर्थं कथयति। भेदवान् विलक्षणः, भेदवान् विलक्षणः इत्याद्युपलक्षणमिदम् इति।
नाम कृष्णात् भेदवान्, कृष्णात् विलक्षणः इति एवं रीत्या अपि अन्येपि प्रयोगाः शक्यन्ते। नाम भेदवान्, विलक्षणः इत्यादीनां शब्दानां प्रयोगे अपि अत्र पञ्चमी विभक्तिः अन्यशब्दस्य अर्थग्रहणसामर्थ्यात्, नाम एतदर्थकानामपि ग्रहणं भवति इति व्याख्यानबलात् पञ्चम्याः निर्वाहः कर्तुं शक्यते। कथयति कृष्णप्रतियोगिकभेदवान् इत्यर्थः। एवं खलु, कृष्णः कृष्णप्रतियोगिकभेदवान् नाम कृष्णः प्रकृते नाम अत्र यः भेदवान् अस्ति सः कृष्णप्रतियोगिकः वर्तते इति भावः। कृष्णः अनुयोगिकः इति वा इति अत्र द्रष्टव्यं, चिन्तनं कर्तव्यं। तर्कपरिभाषा तर्कशब्दावलीदृष्ट्या अपि भेद नाम कृष्णस्य प्रतियोगिभूतः अयं यः वर्तते, कः यः भिन्नः वर्तते, कस्यापेक्षया, कृष्णस्यापेक्षया। तर्हि अनुयोगित्वम् इति तत्सर्वमत्र विवक्षितं वर्तते वा इति द्रष्टव्यं। कथयति षष्ठ्यपवादोऽयं, नाम षष्ठ्याः अपवादः एषः वर्तते। कथयति अन्यादिशब्दानाम् अवधिनियमसत्त्वे अपि संयोगविश्लेषाभावात् अपादानत्वस्य न प्रसक्तिः इति। अन्यादि शब्दाः ये वर्तन्ते तेषाम् अवधिनियमसत्त्वेपि, नाम अवधिनियमसत्त्वं तत्र वर्तते, अवधिनियमस्य विद्यमानता तत्र वर्तते, तथापि संयोगविश्लेषाभावात्, नाम तत्र यः कोऽपि संयोगः अथवा विश्लेषः नास्ति खलु। संयोगः नाम विश्लेषः। अभावात् अपादानत्वस्य न प्रसक्तिः, नाम अपादानत्वं तत्र न भवति, अन्यथा तु अपादाने पञ्चमी इत्यनेन एव सिद्ध्यति स्म। एवमग्रेपि, नाम एवमेव अग्रेपि बोध्यम् इति। एवं खलु, तत्र अन्य आरात् इतर आरात् इति विषये अपि अस्ति खलु, तद्विषये अपि द्रष्टव्यम्। आरात् वनस्य दूरं समीपं वेत्यर्थः। मूले उदाहरणं दत्तं खलु, तत्र वनस्य दूरं समीपं वा इति तत्र अर्थः वर्तते। कस्य? आराद् वनात्। कथयति आराद् दूरसमीपयोः इत्यमरः, नाम अमरकोशकारेण तद् इत्थं लिखितं वर्तते, आरात् दूरसमीपयोः। अग्रे कथयति, अग्रे शब्दः वर्तते हृदे कृष्णात्। हृदे इति एकारान्तम् अव्ययम्, अपि च आरात् इति गतम् अव्ययं यत् पठितं तस्य प्रयोगः स्पष्टः खलु। नाम समीपार्थेपि प्रयुज्यते, दूरार्थेपि प्रयुज्यते। देहलीराज्यं केरळराज्यात् आरात् वर्तते, दूरे वर्तते इति। कर्णाटकराज्यं केरळराज्यात् आरात् अस्ति, अर्थात् समीपे अस्ति, नाम देहली अपेक्षया समीपे अस्ति इति भावः। एवं खलु। अग्रे कथयति हृदे इत्येकारान्तम् अव्ययं, नाम हृदे इति यद्वर्तते तत् एकारान्तम् अव्ययं वर्तते। हृदे वर्जने इत्यमरः इति कथयति। कथयति कृष्णस्य वर्जने सुखं नास्ति इत्यर्थः। मूले उक्तं खलु हृदे कृष्णात्, वाक्यस्य कश्चन अंशः उक्तः, वाक्यं पूरयितुं शक्यते। हृदे कृष्णात् सुखं नास्ति, कृष्णसमये तस्य प्रजाजनाः इत्थं कथयन्ति, यतोहि श्रीकृष्णः तथा
सर्वत्र नीतिकुशलः, व्यवहारकुशलः, देवत्वसम्पन्नः च। अतः कृष्णस्य वर्जने सुखं न, तं यदि त्यजामः अथवा तद्विना सुखं सुतरां नास्ति। अतः हृदये इति योगे पञ्चमी विभक्तिः भवति। अतः हृदये कृष्णात् इत्युच्यते। कथयति क्व कर्म प्रध्वंसः फलति पुरुषाराधनं हृते इति। पुरुष आराधनं यद् वर्तते तस्मात् आराधनात् हृते क्व कर्म प्रध्वंसः फलति कर्मणां प्रध्वंसः क्व फलति इति अन्वयः। क्वचित् कृतः प्रयोगः एषः। कदाचित् इति शिवरहस्यान्तर्गत स्तुतिगतः प्रयोगस्त्वार्षः। अयं प्रयोगस्तु आर्षः इत्युच्यते। वस्तुतः द्वितीया न भवति। पुरुषाराधनं हृते इति अस्ति खलु। वस्तुतः द्वितीया न भवति, परन्तु श्रूयते चेत् अयं प्रयोगः आर्षः इति वक्तव्यं तावदेव। एतादृशाः प्रयोगाः आर्षत्वात् स्वीक्रियन्ते, परन्तु अस्मदादिभिस्तु एतादृशाः प्रयोगाः कर्तुं नैव शक्यन्ते। कुतः? अस्माभिस्तु प्रसिद्धे व्यवहारे रूढैः भाव्यम्। अस्मत्पुरतः ज्येष्ठैः लिखितं यद्व्याकरणं, या भाषायाः या मर्यादा संरक्षिता वर्तते, तस्यां मर्यादायां भाव्यं। वयं द्वितीयां प्रयोक्तुं न शक्नुमः। कश्चन शिष्टः वर्तते यदि, सः करोति चेत् अस्तु, समर्थनाय कथञ्चित् अयं प्रयोगः आर्षः इति कथयामः, तावदेव। आर्षः तु आर्ष एव भवति। सः साधुः अपि न भवति, असाधुः अपि न भवति इति अस्ति वस्तुतः। तस्य साधुत्वम् इत्यपि न कथयामः, असाधुत्वम् इत्यपि न कथयामः। आर्षत्वात् स्वीकुर्मः, तावदेव इति भवति। परन्तु उपायान्तरमपि कथयति किम्? ततोऽन्यत्रापि दृश्यते इति वा द्वितीया। ततः अन्यत्रापि दृश्यते भोः इति द्वितीया वा तत्र उच्यते, वक्तुं शक्यते इति, यदि प्रयोगः दृश्यमानः वर्तते। अग्रे गति ऋते द्वितीया च इति चान्द्रं सूत्रं। तत्र चान्द्रव्याकरणे क्वचित् ऋते इति शब्दयोगे द्वितीया विभक्तिः अपि दृश्यते। ऋते द्वितीया च इति तत्र उच्यते। एवं खलु इति ऋते शब्दयोगे उक्तम्। इदानीम् अग्रे किमस्ति सूत्रे? अन्य आरात् इतर ऋते इत्यपि जातं दिक्शब्द इति वर्तते। कथयति व्याख्याता? दिक्शब्दयोग उदाहरति, अर्थात् दिक्शब्दयोगे उदाहरति इति। किमुदाहरति? पूर्वो ग्रामात्, मूले पश्यन्तु, पूर्वः ग्रामात्। दिक्शब्दः कः? पूर्व वर्तते। अतः तद्योगे पञ्चमी विभक्तिः भवति। अतः ग्रामात् इत्यत्र पञ्चमी विभक्तिः अस्ति इत्यर्थः। व्याख्याता कथयति ग्रामावधिकपूर्वदिग्वर्ति ग्रामाः इत्यर्थः। ग्रामः अवधि नाम सीमाविशेषः, यतः आरभ्यते, तादृशग्रामावधिकपूर्वदिग्वर्ति नाम तस्मात् ग्रामात् पूर्वदिशि वर्तते कश्चन, अथवा यत्किमपि। पूर्वग्रामात् देवालयः वर्तते, पूर्वग्रामात् यज्ञशाला वर्तते इत्यपि वक्तुं शक्नुमः। सम्यक्। ततः अग्रे कथयति ननु चैत्रात् पूर्वः फाल्गुनः इत्यत्र पूर्वशब्दस्य कालवाचकतया दिग्वाचकत्वाभावात्। चैत्रात् पूर्वः फाल्गुनः, एवं खलु? इत्यत्र पूर्वशब्दस्य कालवाचकं, पूर्वशब्दः यः अस्ति सः तत्र कालवाचकत्वं भजते। तत्र चैत्रः यत्र वर्तते तस्मात्
पूर्वदिशि फाल्गुनः वर्तते इति कदापि अर्थः उच्यते वा? कदापि न उच्यते। चैत्रादयः शब्दास्तु कालवाचकाः खलु वर्तन्ते, एवं खलु। अतः चैत्रात् पूर्वः फाल्गुनः इत्यत्र पूर्वशब्दस्य कालवाचकतया दिग्वाचकत्वाभावात् दिग्वाचकत्वं न भवति। कथं तद्योगे पञ्चमी इत्यतः नाम तद्योगे तर्हि पञ्चमी कथमुच्यते इति कृत्वा आह नाम कथयति। किं कथयति? दिशि दृष्ट इति। तत्र उच्यते दिशि दृष्टशब्दः दिक्शब्दः मूले उक्तं खलु वा न वा? सूत्रस्य मूले दिक्शब्द इति अस्ति खलु, तस्य अर्थः कः, तस्य विग्रहः कथं, नाम तस्य अर्थः कथं ज्ञातव्यः? नाम दिशि दृष्टशब्दः, नाम दिशि क्वचित् दृष्टशब्दः दिगर्थे एव प्रयुक्तः शब्दः इति न। दिशि दिगर्थे दृष्टः क्वचित् शब्दः यदि तत्र कालवाचकत्वेनापि प्रयुज्यते अथवा कस्मिंश्चिद् वा अर्थे प्रयुज्यते, तत्र तद्योगे पञ्चमी विभक्तिः शक्या इति विग्रहः अत्र कर्तव्यः। दिशि दृष्टशब्दः व्याख्याता कथयति रूढ्या दिग्विशेषवाचकाः पूर्वादयः एव गृह्यन्ते इत्युच्यते। नाम रूढ्या रूढिद्वारा व्यवहारस्य रूढ्या दिग्विशेषवाचकाः पूर्वादयः एव अत्र गृह्यन्ते, न त्वैन्द्रीककुबादयः। अन्योपि सिद्धान्तः अस्ति अत्र। ऐन्द्री ककुप् इति अवान्तरदिशः भवन्ति खलु, यथा तत्र उत्तरपूर्वयोः मध्ये अथवा पूर्वोत्तरयोः मध्ये कश्चन भागविशेषः भवति, तत्कृते अपि किञ्चन नाम भवति, यथा ऐन्द्री ककुब् इति एवं रीत्या तादृशाः दिक्शब्दाः अत्र नैव गृह्यन्ते इति कथयन्ति। तेन सम्प्रति देशकालवृत्तिना योगे अपि भवति। सम्प्रति इति कथयति कदाचित् दिग्वाचकानाम् इदानीं कालवाचकानामपि योगे पञ्चमी भवति इत्यर्थः। नाम दिग्वाचकत्वेन व्यवहृताः शब्दाः क्वचित् अधुना कालवाचकत्वेन कस्मिंश्चित् प्रसङ्गे व्यवह्रियमाणाः सन्ति, यथा पूर्वशब्दः दृष्ट एव अस्माभिः, तद्योगे अपि पञ्चमी विभक्तिः भवत्येव इत्यर्थः इति अर्थः तत्र उच्यते इति भावः। ततः अग्रे कथयति नन्वेवं सति पूर्वं कायस्य इत्यत्रापि स्यात्। तत्र मूले उदाहरणमपि दत्तं खलु, चैत्रात् पूर्वः फाल्गुनः इति उदाहरणं मूले दत्तं। चैत्रात् पूर्वः फाल्गुनः, तदुदाहरणं दृष्टम्। इदानीम् अग्रे कः पक्षः अस्ति तद्द्रष्टव्यं। नन्वेवं सति पूर्वं कायस्य इत्यत्रापि स्यात्, नाम अत्रापि पूर्वशब्दः दिशि दृष्टः कदाचित् क्वचित् शब्दः कायस्य भागविशेषार्थे नाम शरीरस्य भागविशेषार्थे प्रयुज्यमानः वर्तते इति कृत्वा प्रकृते अपि तत्र पञ्चमी विभक्तिः स्यात् खलु, परन्तु तथा न भवति, तत्र षष्ठी एव भवति। कथयति स्यात् इत्यतः अवयववाची इति मूले पश्यन्तु। अवयववाचियोगे तु न, नाम अवयववाचकः दिशि दृष्टः क्वचित् शब्दः अथवा दिशि दृष्टः क्वचित् शब्दः, नाम दिगर्थे प्रयुज्यते क्वचित् शब्दः, यदि एतादृशः क्वचित् शब्दः यः दिगर्थे प्रयुज्यते सः यदि अवयववाची यदि भवति तद्योगे तु पञ्चमी विभक्तिः न भवति। कुतः? तत्र कारणं किं? तत्र प्रमाणम् अस्ति। किं कथयति? तस्य परम् इति मूले पश्यन्तु। तस्य परम् आम्रेडितं, तस्य परमाम्रेडितम् इत्यत्र कथं छेदः? तस्य परम् आम्रेडितं सूत्रं पूर्वं पठितं खलु अस्माभिः सन्ध्यादौ।
सन्धि इत्यादि प्रकरणे सन्धिप्रकरणे पठितं खलु। तस्य परमां रेडितं, तस्य परं, तत्र तस्य परं यद्वर्तते, तस्य आम्रेडिति संज्ञा नाम तस्य कस्य द्विरुक्तस्य, तदेव कथयति व्याख्याता। तस्य इति प्रकृतं द्विरुक्तं परामर्शति सूत्रे तस्य इत्यनेन, तस्य परमाम्रेडितम् इत्यनेन, तस्य इत्यनेन द्विरुक्तस्य, एवं खलु। ततः द्विरुक्तस्य परं परावयवभूतं, नाम द्विरुक्तस्य यत् परं भवति अर्थात् परावयवभूतं यद् भवति आम्रेडितम् इति तदर्थः। तस्य आम्रेडितम् इति अर्थः भवति, नाम संज्ञा भवति इति। परावयवभूतम् इति तत्र अवयवार्थे परशब्दः प्रयुक्तः वर्तते, तद्योगे च सूत्रकारेण षष्ठीविभक्तिः प्रयुक्ता वर्तते। अतः एतेन ज्ञायते यत् पूर्वशब्दः पूर्वादयः दिशि दृष्टाः शब्दाः क्वचित् अवयवार्थे प्रयुक्ताश्चेत् तदा पञ्चमेन, तदा षष्ठी एव। कथयति पूर्वं कायस्य इति मूले पश्यन्तु, पूर्वं कायस्य कथयति शरीरस्य पूर्वावयवः इत्यर्थः। सम्यक् इति दिक्शब्दसन्दर्भे, नाम दिक्शब्द इति शब्दसन्दर्भे कश्चन विशेषः अत्र अस्माभिः दृष्टः। सम्यक् अग्रे कथयति अञ्चुधातुः उत्तरपदं यस्य सः, अञ्चूत्तरपदे इत्युक्तं खलु, अन्यारादिवर्ते दिक्शब्दाञ्चूत्तरपद, तर्हि उत्तरपद इत्यस्य विग्रहं करोति। अञ्चुधातुः उत्तरपदं यस्य सः अञ्चूत्तरपदः। कः सः कथयति प्रागादिदिक्शब्दः, प्राक् अवाक् प्राक् उदीच् इत्यादयः अञ्चूत्रपदाः शब्दाः शब्दाधिकारे अस्माभिः विस्तरेण पठिताः, एवं खलु। कथयति प्रागादिदिक्शब्दः, कथयति अग्रे न तु सध्यङ् इत्यादिशब्दोऽपि, सध्यङ् इत्यादिशब्दस्तु अत्र न गृह्यते। कुतः? दिक्शब्दसाहचर्यात् इति। दिक्शब्दसाहचर्यत्वं प्रकृते वर्तते इति। प्रागादिदिक्शब्द एव अत्र ग्राह्यः, सध्यङ् इत्यादिशब्दः न ग्राह्यः, यः दिक्शब्दः नास्ति, नाम सध्यङ् इति दिक्शब्दः नास्ति। अतः दिक्शब्दसाहचर्यात् प्रकृते प्रागादिदिक्शब्दः एव अञ्चूत्रपदः ग्राह्यः इति भावः। अञ्चूत्रपदः प्रागादिदिक्शब्दः स्यात् इति भावः। कथयति तेन सध्यङ् देवदत्तेन इत्यत्र न पञ्चमी, देवदत्तेन इत्येव भवति, देवदत्तात् इति पञ्चमी न भवति इति भावः। सध्यङ् शब्दश्च अस्माभिः शब्दाधिकारे पठितः। सम्यक् अग्रे प्रकृते उच्यते व्याख्यात्रा ननु दिक्शब्दत्वादेव सिद्धेन किं भोः अञ्चूत्रपदः अपेक्षितः, कः सः इति चेत् प्रागादिदिक्शब्दः अपेक्षितः। तर्हि दिक्शब्दत्वादेव खलु पञ्चमी सिद्धः भवति, कुतः अञ्चूत्रपदत्वम् इति उच्यते? तद् कथयति ननु दिक्शब्दत्वादेव सिद्धे अञ्चूत्रपदग्रहणं व्यर्थमित्यतः अञ्चूत्रपदस्य इति मूले अवलोकने। अञ्चूत्रपदस्य तु दिक्शब्दत्वे अपि षष्ठ्यतसर्थप्रत्ययेन इति षष्ठीं बाधितुं पृथग्ग्रहणम्, एवं खलु। सूत्रमग्रे पठिष्यते। किं सूत्रं? षष्ठ्यतसर्थप्रत्ययेन इति। तत्र व्याख्याता कथयति, मूलस्य तु विषयः अस्माभिः स्पष्टीकृत एव। व्याख्याता कथयति
षष्ठ्यतसर्थ इत्यनन्तरं परत्वात् प्राप्ताम् इति शेषः इत्युच्यते। एवं खलु। तत्र अस्य यद्यपि सूत्रं वयम् अग्रे पठिष्यामः तथापि सरलतया अत्र किञ्चित् अर्थम् अवलोकयामः चेत् अग्रे स्पष्टीभविष्यति। एतद्योगे षष्ठी स्यात् अतसर्थप्रत्ययेन, नाम तादृशः प्रत्ययः यः तसर्थः नास्ति, तसर्थे च कः प्रत्ययः भवति इति ईषत् वयम् अग्रे पठिष्यामः। अत्रापि विस्तरेण तु तद्धितेषु अपि पठिष्यते। अतः षष्ठीविभक्तिः भवति इति तदेव दिक्शब्दे पञ्चमी, दिक्शब्दयोगे पञ्चमी या विहिता भवति तस्याः अपवादः भवति। एषः कः षष्ठ्यतसर्थप्रत्ययेन, तत्र उच्यते ग्रामस्य दक्षिणतः, ग्रामस्य पुरस्तात्, ग्रामस्य उपरिष्टात् इत्येवम् उच्यते। सम्यक्। तर्हि मूले पश्यामः पुनः किमुक्तमिति चेत् अञ्चूत्रपदस्य तु दिक्शब्दत्वेपि षष्ठ्यतसर्थ इति षष्ठीं बाधितुं पृथग्ग्रहणम् इति व्याख्याता अत्र किं कथयति, षष्ठ्यतसर्थ इत्यनन्तरं परत्वात् प्राप्तामिति शेषः। एवं खलु। अतः प्रागादिदिक्शब्दः सूत्रे पठितः दिक्शब्दः इत्यनेन साधयितुं शक्येत, परन्तु प्रयोजनं सूत्रे पठितस्य दिक्शब्दस्य इत्यस्य अपवादः भवति षष्ठ्यतसर्थप्रत्ययेन, परन्तु अञ्चूत्रपदत्वेन दिक्शब्दः यः पठितः भवति तस्य तु अपवादः षष्ठ्यतसर्थप्रत्ययेन इति न भवेत्, परन्तु तत्प्रबाध्यापि अञ्चूत्रपदत्व विषयः अत्र तिष्ठेत्। तदर्थम् अञ्चूत्रपदम् इत्युक्तम्। एवं खलु। किमुक्तं प्राक् प्रत्यग्वाग्रामात् इति प्रयुक्तं खलु। प्राक् प्रत्यग्वाग्रामात् इति नाम ग्रामात् प्राक् अर्थात् ग्रामात् पूर्वस्यां दिशि, ग्रामात् प्रत्यक् अर्थात् पश्चिमस्यां दिशि इति, पश्चिमदिशि इति कथयति। ग्रामावधिकः इत्यर्थः। नाम ग्रामात् प्राग् वर्तते कः देवालयः, ग्रामात् प्रत्यक् वर्तते कः श्मशानः इति किमपि इति अञ्चूत्रपदग्रहणस्य प्रयोजनं महदेव किञ्चन भवति, तदस्माभिः अत्र दृष्टम्। ततः अग्रे तत्र उक्तम् आजिति इति। सूत्रे अग्रिमः विषयः भवति खलु एषः। अन्यारातिदिक्शब्दाञ्चूत्र पदा उत्तरपद आच् इत्यस्ति खलु, आजिति। तर्हि आच् प्रत्ययान्तयोगे उदाहरणं वक्ष्यते इति सूचनमिदं, नाम मूले यदुक्तं किम् आच् इति। आच् इति कश्चन प्रत्ययः, तद्योगे उदाहरणं वक्ष्यते। कथयति दक्षिणाग्रामात् इत्यस्ति उदाहरणं। नाम ग्रामात् दक्षिणस्यां दिशि अथवा दक्षिणदिशि कश्चन इति किमपि वाक्यस्य भागविशेषः। कथयति ग्रामावधिकायां दक्षिणस्यां दिशि इत्यर्थः। अत्र दक्षिणा इत्यत्र आच् इति प्रत्ययः भवति। सूत्रमेकं तद्धितेषु पठिष्यते, दक्षिणादाच् इति तत्र पठिष्यते। सम्यक्। ततः अग्रे भवति आहीति। आहि दक्षिणादाहि ग्रामात् इति नाम व्याख्या दत्ते। आहि प्रत्यान्तयोगे उदाहरणसूचनमिदं दक्षिणादाहि ग्रामात् कथयति ग्रामावधिकायां दक्षिणस्यां दिशि दूरे इत्यर्थः। अत्र आहि इति प्रत्ययः वर्तते, प्रत्ययग्रहणे तदन्ताः ग्राह्याः। आचपि प्रत्ययः एव, अतः प्रत्ययग्रहणे तदन्ताः ग्राह्याः, अतः तदन्तस्य ग्रहणं कृतमपि। सम्यक्।
इति अस्ति कश्चन विशेषः। अग्रे कथयति आहि च दूरे इत्याहि प्रत्ययः क्व दक्षिणाहि इत्यत्र एवं खलु तद् दक्षिणस्यां दिशि इत्येव अर्थः अत्रापि आहि प्रत्ययद्वारा अत्र लभ्यते। विशेषस्तु तद्धितेषु पठिष्यते। कथयति आच आहि प्रत्ययान्तयोः दिक्शब्दत्वे अपि षष्ठ्यतचर्थप्रत्ययेन इति षष्ठीं बाधितुं पृथग्ग्रहणम् एवं खलु इति अस्ति। नाम अस्यापि प्रयोजनं वर्तते। षष्ठ्यतचर्थ इत्यस्य एव बाधनाय इति अत्र आहि प्रत्ययस्य पृथक्तया ग्रहणं कृतं वर्तते इति भावः। कथयति अग्रे नन्वेवमपि भवात् प्रभृति आरभ्य वा सेव्यः हरिः। भवात् प्रभृति अथवा भवात् आरभ्य वा सेव्यः हरिः इत्यादौ कथं पञ्चमी मानव प्रभृतिशब्दः अस्ति, आरभ्य इति शब्दः वर्तते। एतद् अव्ययद्वयम् अथवा एतत् शब्दद्वययोगे पञ्चमी विभक्तिः कथम् इत्याशङ्क्यते। कथयति कुतः अन्यादिशब्दयोगाभावात् इत्यतः अन्यादिषु शब्देषु तु प्रभृति इति न दृश्यते, आरभ्य इति न दृश्यते। अतः कथम् अनयोः द्वयोः योगे सति पञ्चमी विभक्तिः वक्तव्या इत्यतः अतः कथयति किं कथयति इति चेत् अपादान इति एवं खलु तत्र मूले द्रष्टव्यम्। आम् अपादाने पञ्चमी इति सूत्रे कार्तिक्याः प्रभृति इति भाष्यप्रयोगात् प्रभृत्यर्थयोगे पञ्चमी इत्युच्यते। व्याख्याता कथयति प्रभृत्यर्थकशब्दयोगे इत्यर्थः। नाम प्रभृति इति शब्दः आरम्भः द्योतकः भवति। तस्मिन् अर्थे अन्येपि शब्दाः आरभ्य इत्यादयः ये भवन्ति प्रयुक्ताः ल्यबन्तत्वेन तेषां योगे अपि पञ्चमी विभक्तिः भवति। अथवा साक्षात् प्रभृति अथवा आरम्भः इति शब्दः ल्यबन्त एव अपेक्षितः इति नास्ति। तस्मात् आरभ्य इति सामान्यतया प्रयुञ्जमहे खलु। तस्मात् आरम्भः भवतु इति खलु वदामः। इत्यादिषु स्थलेषु अपि तद् प्रभृत्यर्थकशब्दयोगः केवलः तत्र अपेक्षितः। कथयति तथा हि अपादाने पञ्चमिति सूत्रे भाष्ये यतश्चाध्वकालनिमानम् इति वार्तिकं पठित्वा कार्तिक्याः आग्रहायणिमासे इति उदाहृत्य इदन्न वक्तव्यम् इति तद्वार्तिकप्रत्याख्यानम् उपक्षिप्य इदमत्र प्रयोक्तव्यं सन्न प्रयुज्यते। कार्तिक्याः प्रभृति आग्रहायणीमासे इत्युक्तम्। प्रभृतिशब्दाभावेऽपि तदर्थसत्तया पञ्चमी सिद्धा इत्यर्थः। भाष्य प्रामाण्येन भाष्यप्रयोगेन ज्ञायते प्रभृत्यर्थकशब्दप्रयोगे पञ्चमी विभक्तिः भवति इति। कथयति एवं वदता भाष्यकृता प्रभृत्यर्थकशब्दयोगे पञ्चमी इति वचनं ज्ञाप्यते। नाम भाष्यस्य प्रयोगान् दृष्ट्वा भाष्यस्य विवरणं दृष्ट्वा भाष्यस्य व्यवहारं दृष्ट्वा तत्र प्रभृत्यर्थकशब्दाः ये वर्तन्ते तेषां योगे पञ्चमी विभक्तिः भवति इति ज्ञायते। अग्रे कथयति अन्यथा पञ्चम्यर्थं वार्तिकस्य आवश्यकत्वात् असङ्गतिः स्पष्टैव इति। वार्तिकस्य पञ्चम्यर्थम् आवश्यकत्वात् तदसङ्गतिः भाष्यविवेचनस्य सङ्गतिः स्पष्टैव स्यात् इति। नाम भाष्यस्य असङ्गतिः स्यात् इति भावः। एवं खलु इति अस्ति।
कथयति। एवञ्च प्रभृतिशब्दपर्यायशब्दयोगे अपि पञ्चमी भवति। अत एव कार्तिक्याः प्रभृतिभाष्यव्याख्यावसरे तत आरभ्य इत्यर्थः इति कैयटः तस्य अर्थम् एवं करोति, तत आरभ्य कथयति। तत्र हि ततः इति पञ्चम्यास्तसि एतत् सर्वम् अभिप्रेत्य उदाहरति भवात् प्रभृति आरभ्य वेति इति। भवः उत्पत्तिः अथवा जन्म, आरभ्य इत्यस्य अवधिं परिगृह्य इत्यर्थः। प्रभृति इति अव्ययम् अपि एतदर्थकमेव। कथयति भवम् अवधिं, भवम् अर्थात् अवधिं परिगृह्य हरिः सेव्यः इत्यर्थः। भवात् प्रभृतिः हरिः सेव्यः। भवो नाम तदेव जन्मनः आरभ्य हरिः सेव्यः इति भावः। कथयति उत्पत्तिलक्षणात्मकपूर्वावधिकोत्तरकाले सर्वदा आमरणं हरिः सेव्यः इति यावत् यः ईश्वरः सर्वस्मिन्नपि काले विद्यते, विराजमानः वर्तते, सः अस्माभिः तदेव सर्वदा सेव्यः इति भावः। उत्पत्ति पूर्वावधिककालोत्तरकाले सर्वदापि अनवरतं तस्य सेवनं, स्मरणं, ईश्वरस्मरणं, कर्मयोगेन तस्य पूजा सर्वदा कर्तव्या इति यावदिति उच्यते। कथयति अत्रारभ्य क्रियापेक्षया कर्मत्वविवक्षायां द्वितीयैव इति। अत्र आरभ्य इति क्रियापेक्षया कर्मत्वविवक्षायां द्वितीया एव। उभयविभक्तेः कारकविभक्तिः बलीयसी इत्युक्तेः। ततः अग्रे कथयति तथा सूर्योदयम् आरभ्य आस्तम् अयाज्जपति, आस्तमयाज्जपति इत्यादौ शेषत्वविवक्षायां तु षष्ठीं बाधित्वा भवशब्दात् पञ्चमी। यथा इत्यादौ इत्युक्तं। किमुक्तम् अत्र आरभ्य इति क्रियापेक्षया कर्मत्वविवक्षा, नाम क्रियायाः अपेक्षां पुरस्कृत्य कर्मत्वविवक्षा यदि अस्ति तर्हि द्वितीयापि सम्भवति इति कथयन्नस्ति व्याख्याता। सम्यक्। शेषत्वविवक्षायां तु षष्ठीं बाधित्वा भवशब्दात् पञ्चमी। शेषत्वविवक्षायां तु अन्या कापि विभक्तिः न, तदा तु पञ्चमी विभक्तिः एव भवति इति भावः। सम्यक्। अग्रे प्रभृतिशब्दयोगे तु आरभ्य इत्यर्थे कदापि न द्वितीया। आरभ्यविषये कथञ्चित् साधितं द्वितीयापि शक्यते इति, परन्तु प्रभृतिशब्दयोगे तु कदापि द्वितीया विभक्तिः न भवति। कथयति प्रभृतिशब्दार्थस्य अवधिं परिगृह्य इत्यस्य अवध्यादिघटितत्वेन क्रियात्वा भावात्। अत्र क्रियात्वा भावः भवति, नाम क्रियात्वं सङ्गच्छते इति कृत्वा तत्र पञ्चमी एव भवति, द्वितीया न भवति इत्युच्यते। इति तत्र कश्चन विशेषः उक्तः। यद्यपि भाष्यादिविवरणं मूले नोक्तं, तथापि मूलस्य इतोपि स्पष्टतया बोधः जायेत इति एतदर्थं व्याख्यात्रा विस्तरेण उक्तम्। अधुना तत्र अग्रे उच्यते अपपरिबहिः इति। मूले पश्यन्तु, अपपरिबहिः इति समासविधानात् इति समासविधानात् ज्ञापकात् बहिर्योगे पञ्चमी ग्रामात् बहिः इति। तत्र सूत्रमेकं वर्तते, अपपरिबहिरञ्चपः पञ्चम्या इति। तत्र कस्सूत्रस्य अर्थः इति चेत् तत्र अपपरिबहिः अञ्चूच
एते पञ्चम्यन्तेन सह समस्यन्ते। यथा अपविष्णोः, तत्र समासः भवति अपविष्णु, अव्ययीभावसमासः भवति। एवमेव परिविष्णु, एवं बहिर्वनम् इति, एवं खलु। एते पञ्चम्यन्तेन सह समस्यन्ते इति उच्यते। सम्यक्। अतः तत्र पञ्चम्यन्तेन समस्यते इति खलु उच्यते। तर्हि बहिः, तत् बहिर्वनम् इति खलु उदाहरणं। तत् बहिः इति पञ्चम्यन्तेन समस्यते। तत्र विग्रहः क्रियते बहुव्रीहौ क्षन्तव्यः अव्ययीभावे। कः विग्रहः क्रियते? बहिः वनात् समासः क्रियते चेत् बहिर्वनम् इति भवति, अव्ययीभावसमासः भवति। एवं खलु। तच्च समासप्रकरणे विस्तरेण अस्माभिः पठिष्यते। सम्यक्। ततः तत्र पश्यन्तु, पञ्चम्यन्तेन सह समस्यते इत्युच्यते। बहिः योगे पञ्चमी विधानं तु केनापि सूत्रेण न कृतं खलु। न कृतं चेत् पञ्चम्यन्तेन उच्यते, तर्हि एतेन ज्ञायते यद् बहिः इति शब्दस्य योगे पञ्चमी विभक्तिः भवति। यतोहि बहिः इति शब्दस्य, इति अव्ययस्य तत्र पञ्चम्यन्तेन सह समासं कथयन् अस्ति सूत्रकारः। केन सूत्रेण? अपपरिबहिरञ्च वः पञ्चम्येन इत्यनेन, पञ्चम्या इत्यनेन। अतः एतद् ज्ञापकं भवति यद् बहिः इति योगे पञ्चमी विभक्तिः अपि भवति। तत्र व्याख्याता कथयति, पश्यन्तु। बहिःशब्दयोगे पञ्चमीं सिद्धवत् कृत्य अपपरिबहिरञ्च वः पञ्चम्या इति समासविधानात् बहिःशब्दयोगे पञ्चमी विज्ञायते इत्यर्थः। समासविधानम् अत्र ज्ञापकं भवति यद् बहिर् इति शब्दयोगे पञ्चमी विभक्तिः भवति इति भावः। कथयति, इदञ्च अपपरिबहिरञ्च वः पञ्चम्या इति सूत्रे भाष्ये स्पष्टम् इति वयं न वदामः। भाष्यकारेण अपि अत्र स्वकीयम् अभिमतं कृतं वर्तते। कथयति, करस्य करभो बहिः इति त्वसाध्वेव न, करभात् बहिः इति खलु वक्तव्यं, परन्तु करस्य बहिः इति अन्वयं यदि कुर्मः, करस्य करभो बहिः, तर्हि करस्य इति षष्ठी तु असाधु एव। पञ्चम्या तत्र भूयेत, एवं खलु। कथयति, ज्ञापकसिद्धं न सर्वत्र इति वा कथञ्चित् समाधेयम्। ज्ञापकेन यत् सिद्धं भवति तत् सार्वत्रिकं न भवति, क्वचित् भवति क्वचिन्न भवति, एवं खलु। अतः सर्वत्र बहिः इत्यस्य योगे पञ्चमी विभक्तिः एव भवति इति तु नास्ति। क्वचित् तत्र विभक्त्यन्तरमपि शक्यते, परन्तु ज्ञापकसिद्धं न सर्वत्र इत्यादि आश्रयणं प्रयोगं दृष्ट्वैव भवति इति कश्चन विशेषः। सम्यक्। एवञ्च अन्यारादितर्थे दिक्शब्दान् सूत्रपदाः हि युक्ते इति सूत्रस्य अत्र विशेषः सम्पन्नः भवति। बहिःशब्दयोगेपि पञ्चमी पठितैव, उदाहरणमपि मूले दत्तमेव। ग्रामात् बहिः पाठशाला अस्ति इति किमपि अस्माभिः असकृत् प्रयुज्यते इदम् अव्ययं स्वकीये संस्कृतव्यवहारे। सम्यक्। ततः अग्रे वर्तते सूत्रम् अग्रिमं। सूत्रञ्च वर्तते इत्थम्, अपपरिवर्जने इति। पुनः वयं कर्मप्रवचनीयप्रपञ्चे प्रविष्टाः स्मः। पूर्वं कर्मप्रवचनीययोगे द्वितीया विभक्तिः पठिता। इदानीम् अत्र केषाञ्चन कर्मप्रवचनीयानां योगे पञ्चमी विभक्तिः पठिष्यते, एवं खलु। तर्हि अपपरी इत्येकं, वर्जने इति च अपरं। कथयति, तत्र विग्रहः द्रष्टव्यः। द्वे पदे स्तः इत्युक्तं खलु। अपपरी इति प्रथमाविभक्तेः द्विवचनान्तं भवति, वर्जने इति सप्तम्यन्तं भवति।
अपश्च परिश्च अपपरी प्रथमाविभक्तेः द्विवचनान्तमिदं वर्जने इति तु सप्तम्यन्तं भवति। सप्तमी विभक्तेः एकवचनान्तं भवति। कर्मप्रवचनीयाः इति अधिकारसूत्रं यद् अस्माभिः द्वितीयायां विभक्तौ पठितं तस्य अधिकारः अत्र भवति। तदेव व्याख्याता कथयति कर्मप्रवचनीयाः इति अधिकृतस्य द्विवचनेन विपरिणाम इति भावः। कर्मप्रवचनीयौ स्तः इति पूर्वमुक्तं खलु व्याख्यातः। तर्हि सूत्रार्थः मूले एतौ वर्जने कर्मप्रवचनीयौ स्तः। वर्जने नाम निषेधे। कर्मप्रवचनीयौ एतौ स्तः। एतौ कौ अर्थात् अप इति एकः, परि इति च अपरः। सम्यक् इति भावः। ततः अग्रे उच्यते व्याख्याता कथयति वर्जने किं परिषिञ्चति, सर्वतः सिञ्चति इत्यर्थः। अत्र तु वर्जनार्थः कोऽपि नास्ति। कथयति अत्र उपसर्गत्वात् उपसर्गात् सुनोति सुवति इति षत्वं। नाम परि इत्येतस्य उपसर्गत्वं भवत्येव। कुतः? कर्मप्रवचनीयसंज्ञा न भवति। कर्मप्रवचनीयसंज्ञा कुतः न भवति? यतोहि वर्जनार्थः अत्र नास्ति। अतः परि इत्यस्य उपसर्गसंज्ञायाः कर्मप्रवचनीयसंज्ञायाः बाधोऽपि न भवति इति कृत्वा षत्वं निर्बाधं, षत्वं भवत्येव इति भावः। सम्यक्। अस्तु, तर्हि अनयोः वर्जनार्थे कर्मप्रवचनीयसंज्ञा भवति इति तु पठितम्। इदानीम् एकः अपरः इतोपि वर्तते, आङ् इति। तस्यापि कर्मप्रवचनीयसंज्ञा उच्यमाना वर्तते। ततः युगपत् उदाहरणचर्चा अपि अग्रे करिष्यते। अपहरेः संसारः इत्यादीनि उदाहरणानि अग्रे वक्ष्यन्ते। ततः पूर्वं कर्मप्रवचनीयसंज्ञाविशेष एव कश्चन उच्यमानः वर्तते। तत्र अग्रे वर्तते सूत्रम् आङ् मर्यादावचने इत्यस्ति। तत्र आङ् इति प्रथमान्तं भवति। प्रथमाविभक्तेः एकवचनान्तं भवति। ततः मर्यादावचने इति सप्तम्यन्तं भवति। सप्तमी विभक्तेः एकवचनान्तं भवति। एवं खलु। ततः तत्र अत्रापि कर्मप्रवचनीयाः इति अनुवर्तते एव। व्याख्याता कथयति उक्तसंज्ञा इति कर्मप्रवचनीयसंज्ञकः इत्यर्थः। मूले पश्यन्तु, आङ् मर्यादायां कस्मिन् अर्थे? मर्यादार्थे। मर्यादार्थे गम्यमाने आङ् यः वर्तते सः कर्मप्रवचनीयसंज्ञकः भवति इति भावः। एवं खलु। अग्रे कथयति ननु आङ् मर्यादायाम् इत्येव सिद्धे वचनग्रहणं व्यर्थम् इत्यतः। नाम आङ् मर्यादायाम् इत्येव उच्यतां। वचनग्रहणं कुतः? वचनग्रहणस्य अपेक्षा का वर्तते इति चेत् कथयति किं वचनग्रहणादिति। मूले पश्यन्तु, तत्र वचनग्रहणाद् अभिविधावपि इत्युच्यते। नाम मर्यादार्थ एव अत्र न विवक्षितः वर्तते, अभिविध्यर्थोऽपि अत्र विवक्षितः वर्तते इति भावः। को नाम अभिविधिः, का च नाम मर्यादा इत्येतस्मिन् विषयेपि कथयति किं तेन विना इति मर्यादा, तेन सह इति अभिविधिः। सर्वदा स्मर्तव्यं, सरलः उपायः। तेन विना मर्यादा, तेन सह अभिविधिः इति भवति। मूले उक्तमेव खलु वचनग्रहणात् अभिविधावपि। परन्तु मर्यादा का, अभिविधिः का? केन, तेन विना नाम केन विना, तेन सह नाम केन सह इति सर्वम् उदाहरणे इतोपि स्फुटीभविष्यति विषयः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। इतः अग्रे वयम् अग्रिमे पाठे पठिष्यामः। मङ्गलं कुर्मः।
मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च कारकप्रकरणस्यास्य अस्माकं क्रमे 28तमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।